हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ दशमोऽध्यायः। विदुर उवाच अन्तर्हिते भगवति ब्रह्मा लोकपितामहः प्रजाः ससर्ज कतिदा दैहिकीर्मानशिर्विभुः। ये च मे भगवन् पृष्टास्त्वय्यर्था बहुवित्तम तान् वदस्वानुपूर्वेण छिन्दिनः सर्वसंशयान्। सूत उवाच एवं संचोदितस्तेन क्षत्रा कौशारवो मुनिः प्रीतः प्रत्याह तान् प्रश्नान् हृदिस्थानथ भार्गव। मैत्रेय उवाच विरिञ्चोऽपि तथा चक्रे दिव्यं वर्षशतं तपः आत्मन्यात्मानमावेश्य यदाह भगवानजः तद्विलोक्याब्जसम्भूतो वायुना यदधिष्ठितः पद्ममम्बश्च तत्काल कृतवीर्येण कम्पितं तपसा हीयमानेन विद्यया चात्मसंस्थया विपरीतविज्ञानबलो न्यपदवायुं साम्बस तद्विलोक्य व्यदव्यापि पुष्करं यदधिष्ठितम् अनेन लोकान् प्राक्लीनान् कल्पितास्मित्य चिन्तयते पद्मकोशं तदाविश्य भगवत्कर्मचोदितः एकं व्यवाङ्क्षितुरुधा त्रिधा भाव्यं द्विशब्दधा एतावान् जीवलोकस्य संस्थाभेदः समारितः धर्मस्य ह्यनिमित्तस्य विपाकः परमेष्ठ्यसौ। विदुर उवाच यदाथ बहुरूपस्य हरेरद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मन् यथा वर्णयनः प्रभो। मैत्रेय उवाच गुणव्यतिकराकारो निर्विशेषो प्रतिष्ठितः पुरुषस्तदुपादानमात्मानं लीलया सृजते विश्वं वै ब्रह्म तन्मात्रं संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं कालेन व्यक्तमूर्तिना यथेदानीं तथाग्रे च पश्चादप्येतदीदृशं सर्गो नवविधस्तस्य प्राकृतो विकृतस्तु यः कालद्रव्यगुणैरस्य त्रिविधः प्रतिसंक्रमः आद्यस्तु महतः सर्गो गुणवैषम्यमात्मनः द्वितीयस्त्वहमो यत्र द्रव्यज्ञानाक्रियोदयः भूतसर्गस्तृतीयस्तु तन्मात्रो द्रव्यशक्तिमान् चतुर्थ ऐन्द्रियः सर्गो यस्तु ज्ञानक्रियात्मकः वैकारिको देवसर्गः पंचमो यन्मयं मनः षष्ठस्तु तमसः सर्गो यस्त्वबुद्धिकृतः प्रभो षडिमे प्राकृतः सर्गा वैकृतानपि मे शृणु रजो भाजो भगवतो लीलेयं हरिमेधसः सप्तमो मुख्यसर्गस्तु षड्विधस्तस्तु साञ्चयः वनस्पत्योषधिलता त्वक्साराविरुदो द्रुमाः उत्स्रोतस्तमः प्राय अन्तः स्पर्शाविशेषिणः तिरश्चामष्टमः सर्गः षष्ठाविंशतिविधो मतः
अविदो भूरि तमसो घ्राणज्ञारित्यवेदिनः गौरजो महिषः कृष्णः शूकरो गवयोरुरुः द्विषभः पशवश्चेमे अवेरुष्ट्रश्च सत्तम खरोश्वतरो गौरः शरभश्च मरी तथा एते चैकसभाच्छत्तः शृणो पञ्चानखान् पशून् श्वाश्रीगालो वृको व्याघ्रो मार्जारः ससल्लकौ सिंहः कपिर्गजः कूर्मो गोदा च मकरादयः कङ्कगृध्रवटस्येन वासभल्लूकवर्हिणः हंससारसचक्राह्व काकोलूकादयः खगाः अर्वाक्स्रोतस्तु नवमः छत्तरेकविदो नृणां रजोऽधिकः कर्मपरा दुःखे च सुखमानिनः वैकृतास्त्र एवैते देवसर्गश्च सत्तमः वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मकः देवसर्गश्चाष्टविधो विबुधाः पितुरसुराः गन्धर्वाप्सरसः सिद्धा यक्षरक्षांसि चारणाः भूतप्रेतपिशाचाश्च विद्याद्राः किन्नरादयः दशैते विदुराख्याताः सर्गास्ते विशसकृताः अतः परं प्रवक्ष्यामि वंशन्मन्वन्तराणि च एवं रजः पृथः स्रष्टा कल्पादिष्वात्मगुर्हरिः सृजत्यमोघसङ्कल्प आत्मैवात्मानमात्मना। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दशमोऽध्यायः।